ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः सक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुकाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षदां तमोदां संसारिणां करुणयाकपुराणगुह्यं तं व्याससूनुमुभयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्रमुद्रुरुद्रमरुद स्तुन्वन्ति दिव्यैतवैः वेदैः साङ्गपदक्रमपनिषदैः गायन्ति तं सामगाः। ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय चेदे यदमूषपूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वदांसि मे। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ चतुर्विंशतितमोऽध्यायः। मैत्रेयो उवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुशालिनीमाव शुक्लाभिव्याहृतं स्मरन् ऋषिरुवाच माखिदो राजपुत्री तन्मात्मानं प्रत्यनिन्दिते भवतां स्तेक्षरो गर्भम् अधूरां सम्प्रपत्स्यते धृतव्रतासि भद्रं ते दमेन नियमेन च तप्पो द्रविणदानैश्च श्रद्धया चेश्वरं भज सत्त्वयाराधितः शुक्लो विदन्वन्मामगं यशक चेता ते हृदयग्रन्थिम् औदर्यो ब्रह्मभावनक। मैत्रेयो उवाच देवहूत्यभिसन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूढस्थम् अभजद्गुरुं तस्यां बहुतिथे काले भगवान् मधुसूदनः कार्दमं वीर्यमापन्नो जज्ञेऽग्निद्रिवदारुणीम् अवादयंस्तदा व्योम्नि वादित्राणि कनाकनाकां गायन्ति तं स्म गन्धर्वा नृत्यन्त्यः सरसो मुदा पेदुः सुमनसो दिव्याकां केचरैरपवर्जिताकां प्रसेदुश्च दिशः सर्वा अभांसि च मनांसि च तत्कर्दमाश्रमपदं सरस्वत्या परिश्रितं स्वयंभूसाकमृषिभिर्मरीच्यादिभिरभ्यदात् भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुघ्न तत्त्वसङ्ख्यानविज्ञप्त्यै जातं विद्वानजस्वराट् सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितं प्रग्यह्यमाणैरसुरभिः कर्दमं चेदमभ्यदात् ब्रह्मोवाच त्वया मे पचिदिस्ताद कल्पिता निर्व्यलीकदक यन्मे सञ्जगृहे वाक्यं भवान् मादनमानयन् एतावत्येव शुश्रूषा कार्यापि दरिपुत्रकैः भाण्डमित्युनुमन्येद गौरवेण गुरोर्वचक इमा दुःखितरः सभ्य तव वत्स्वसु मध्यमागां सर्गमेदं प्रभावैः स्वैर्बृंहयिष्यन्त्यदेदननेदकां
अदत्स्वं ऋषिमुख्येभ्यो यदा शीलं यदा रुचि आत्मजा परिदेह्यद्य विस्तृणीहि यशो भुवि वेदाहमाद्यं पुरुषम् अवतीर्णं स्वमायया भूतानां शेवधिं देहं बिभ्राणं कपिलं मुने ज्ञानविज्ञानयोगेन कर्माणामुद्धरन् जडाः हिरण्यकेशपद्माक्षः पद्ममुद्रापदाम्बुजः एष मानपिते गर्भं प्रविष्टः कैडबार्दनः अविद्यासंशयग्रन्थिं चित्वा गां विरचरिष्यति अयं सिद्धगणाधीश साङ्ख्याचार्यै सुसम्मतः लोके कपिल इत्याख्यां गन्धाते कीर्तिवर्धनः मैत्रेय उवाच तावाश्वास्य जगत्सृष्टा कुमारै सख नारदक हंसो हंसेन यानेन त्रिधाम परमं ययौ गदेश दद्धृतौ क्षत्तक कर्दमस्तेन चोदितक यदोदितं स्वद्दुहिहृत्य प्रद्वाद्विश्वसृजां ततक मरीचये कलां प्रादात् अनसूयामदात्रये श्रद्धामङ्गिरसे यच्छत् पुलस्त्याय हविर्भुवं पुलहाय गतिं युक्तां क्रदवे च क्रियां सतिं ख्यातिं च भृगवे यच्छत् वसिष्ठायाम् अरुन्धतीम् अधर्वणे ददाचान्दिं यया यज्ञो विदन्यते विप्रर्षभान् कृतोद्वागान् सदारान् समलालयद् तदस्तर्षयक्षक्तः कृतधारा निमन्त्र्यतम् प्रादिष्टन्निपावन्नाः स्वं स्वामाश्रममण्डलं स चावतीर्णं त्रयुगमाम् अज्ञाय विबुदर्षभं विविक्त उपसङ्गम्य प्रणम्य समभाषद अगोपावच्यमानानां निरये स्वैरमङ्गलैः कालेन भूयसा नूनं प्रसीदन्तीह देवताः बहुजन्म विपक्वेन सम्यग्योऽस्गसमाधिना द्रष्टुं यदन्ते यदयः शून्यागारेषु यत्पदं स एव भगवानद्य हेळनं न गणय्यनः गृहेषु जादो ग्राम्याणां यस्वानां पक्षपाशनः स्वीयं वाक्यमृतं कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवान् ज्ञानं भक्तानामानवर्धनः तान्येव ते रूपाणि भगवत्सव यानि यानि च रोचन्ते स्वजनानाम् रूपिणः त्वां सुरुभिस्त्वत्वभूत्सुययाधा सदाभिवादार्हणवादपीडम् ऐश्वर्यवैराग्ययशोवबोध वीर्यश्रिया पूर्तमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिविधं लोकपानम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये आस्माभिपृच्छेद्यपदिं प्रजानां त्वयावतीर्णार्न उदात्पकामः परिव्रजत्पदवीमास्तिदोहं चरिष्ये त्वां हृदि युञ्जन् विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अदाजनि मया तुभ्यं यदवोचद्मृतं मुने एतन्मे जन्मलोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां सम्मदायात्मदर्शने एष आत्मपदो व्यक्तो नष्टकालेन भूयसा तं प्रवर्तयितुं देहम् इमं विद्धि मया वृदं गच्छ कामं मया पृष्टो मयि सन्न्यस्तकर्मणां जित्वा सुदुर्जयं मृत्युम् अमृतत्वाय मां भज मामात्मानं स्वयं ज्योतिर्सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य विशोगो भयमुत्मृच्छसि मात्र आध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चातितरिष्यति मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः व्रतं स आस्थितो मौनम् आत्मैकः शरणो मुनिः निसङ्गो व्यचरत् क्षोणीम् अनग्निरदिने केदनक मनोब्रह्मणि युञ्जानो यत्तत् सदः सदः परं गुणाबभासे विगुणः एकभक्त्यानुभाविते निरहङ्कृतिर्निर्ममश्च निर्द्वन्द्वः समदृक् स्वदृक् पृथक् प्रशान्तधीर्धीरः प्रशान्तोर्मिरिवोदधिः वासुदेवे भगवति सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानां सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वभूतानि भगवत्यभिचात्मनि इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियुक्तेन
प्राप्ता भागवती गतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने चतुर्विंशतितमोऽध्यायः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।